खड्गं कपालं डमरुं त्रिशूलं हस्ताम्बुजे सन्दधतं त्रिनेत्रं दिगम्बरं भस्मविभूषिताङ्गं नमाम्यहं भैरवमिन्दुचूडम्। कवित्वदं सत्वरमेव मोदान् नतालये शम्भुमनोभिरामं नमामि यानि कृतसारमेयं भवाब्धिपारं गमयन्तमाशु। जरादिदुःखौ घविभेददक्ष्यं विरागिसंसेव्यपदारविन्दं नराधिपत्वप्रदमाशु नन्त्रे सुराधिपं भैरवमानतोऽस्मि। शमादिसम्पत्प्रदमानतेभ्यो रमाधवाद्य रचितपादपद्मं समाधिनिष्ठैस्तरसाधिगम्यं नमाम्यहं भैरवमादिनाथम्। गिरामगम्यं मनसोऽपि दूरं चराचरस्य प्रभवादिहेतुं कराक्षिपच्छून्यमथापि रम्यं परावरं भैरवमानतोऽस्मि।